चतुरधिक पञ्चाशदनिरे देवीत्रिंशत्त्रिंशत् मनसि च चतुष्षष्टिरितिये मयूखास्तेषाः विपरीतव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रा सत्राणां स्फटिकघटिका पुस्तककरां सगुणत्वा कथमिव सतां सन्निदधते मधुक्षीराद्राक्षा मधुरीनाफणितयः कवीन्द्राणां चेतः कमलवनबालादपरुचिं भजन्ते ये सन्तः कलिजतरुणामेव भवति विरिञ्चि प्रेयस्य तरुणतरशृङ्गारलहरी कबीराभिर्वाग्वी विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्या विश्वां सहजनति सञ्चिन्तयति यः सकर्ता काव्यानां भवति ममतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरै तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामुर्भिः अरुणिमनिमग्नां स्मरति यः भवन्तस्य तस्य ध्वनहरिणशालीननयना सहोर्वश्या कतिकतिनगीर्वाणगणिका मुखं बिन्दुं कृत्वा कुचयुगमदस्य ददतो अनागतं ध्यायेतो हरमैषिते मन्मथकलां ससज्जः संक्षोभं नयति वनिता इत्यति लघु त्रिलोकीमप्यासु।